ग्रामीणा पत्नी कमलाकरः कश्चन उत्साही तरुणः। तस्य बाल्ये एव तदीयौ मातापितरौ दिवङ्गतौ आस्ताम्। अतः सः स्वस्य मातामह्याः आश्रये वर्धितः आसीत्। सः उत्तमपदवीं प्राप्य नगरे उद्योगं कुर्वन् आसीत्। कमलाकरस्य ग्रामे तस्य अग्रजा मातामह्याः योगक्षेमं पश्यति स्म। एकदा कमलाकरेण त्वरितवार्ता प्राप्ता यत् मातामह्याः महान् ज्वरः, अतः भवता अनुक्षणम् आगन्तव्यम् इति। कमलाकरः सम्भ्रान्तः सन् ग्रामं गतवान्। ग्रामे तस्य मातामही श्वासोच्छ्वासं कर्तुम् अपि कष्टम् अनुभवति स्म। कमलाकरः आगतवान् इति वार्तां ज्ञात्वा सा नेत्रे उद्घाट्य, मरणात् पूर्वं भवतः विवाहः द्रष्टव्यः इति मम महती इच्छा। मम अपेक्षां शीघ्रं पूरयतु कृपया इति वदन्ती रुदितवती। ग्रामस्य कन्यां परिणेतुं कमलाकरस्य किञ्चिदपि इच्छा न आसीत्। सुन्दरीं चतुरां नगरकन्यां परिणेतुं सः इच्छति स्म। अतः सः मातामहीम् उक्तवान्, भवत्याः आरोग्यम् उत्तमं भवतु, अनन्तरं भवत्याः इच्छानुसारम् एव करिष्यामि इति। वत्स, अहम् अधिकानि दिनानि जीवामि इत्यत्र मम विश्वासः नास्ति। भवतः विवाहः द्रष्टव्यः इति एका एव इच्छा अस्ति मम। अतः श्वः एव कामाक्ष्या सह भवतः विवाहं निर्वर्तयिष्यामि इति मातामही उक्तवती। कामाक्षी तस्य प्रतिवेशिनी आसीत्। बहुभ्यः वर्षेभ्यः सा मातामह्याः आत्मीया आसीत्। यदा मातामही कामाक्ष्याः प्रस्तावं कृतवती तदा कमलाकरः किमपि वक्तुम् उद्युक्तः। तावता तस्य अग्रजा हस्तं गृहीत्वा तं बहिः नीतवती। उक्तवती च, कामाक्षी भवतः योग्या कन्या, मातामही तु अधिकदिनानि न जीवति। सा अस्मान् बाल्यतः पालितवती, अतः तस्याः अपेक्षा भवता अवश्यं पूरणीया इति। एवं सर्वेषाम् अनुरोधेन कमलाकरः अनिच्छन् अपि कामाक्षीं परिणीतवान्। अनन्तरं कमलाकरः कामाक्ष्या सह नगरं प्रति प्रस्थितवान्। तदा मातामही तम् उक्तवती, अस्मिन् मासे एव उभाभ्याम् अपि रामापुररामालयं गत्वा देवदर्शनं कृत्वा आगन्तव्यम् इति। मार्गे गमनसमये कमलाकरः पत्नीम् उद्दिश्य, भवती ग्रामस्य महिला इव नगरे मा व्यवहरतु। नगरे विभिन्नवैशिष्ट्यं दृष्ट्वा चकिता मा भवतु। मन्दस्वरेण सम्भाषणं करोतु। सर्वदा मन्दहासः एव भवतु इति बहुधा उपविष्टवान्। 20 दिनाभ्यन्तरे एव कामाक्षी नगरवातावरणानुसारं स्वस्य वेषस्य व्यवहारस्य च परिवर्तनं कृतवती। तथापि कमलाकरः अतृप्त्या, भवती वेणीग्रन्थनं सम्यक् न करोति। किमर्थं बृहत् तिलकं धरति भवती? शाटिकां वृद्धाः यथा धरन्ति तथा धरति भवती इति एवं सर्वदा पत्न्याः उपहासं करोति स्म। तस्मात् कामाक्षी अतीव खिन्ना आसीत्। नगरम् आगतयोः उभयोः मासः अतीतप्रायः। अतः कामाक्षी मातामह्याः वचनं पतिं स्मारितवती। तदा कमलाकरः पत्नीम् उक्तवान्, मातामह्याः अनारोग्यसमये, आवयोः विवाहसमये च मया विरामः स्वीकृतः। अस्माकम् अधिकारी स्वभावेन नाम्ना च उग्रनरसिंहः। सः इदानीं पुनरपि निश्चयेन मह्यं विरामं न दास्यति इति। कामाक्षी क्षणं यावत् विचिन्त्य, भवतः अधिकारिणः नाम उग्रनरसिंहः खलु?
तर्हि तस्य कुलदेवः अपि उग्रनरसिंहः एव भवति। अतः उग्रनरसिंहस्य दर्शनं करणीयम् अस्ति इति तं वदतु, सः निश्चयेन विरामं दास्यति इति पतिम् उक्तवती। अनन्तरदिने कमलाकरः पत्न्या यथा सूचितं तथा एव अधिकारिणम् उक्तवान्। तदा अधिकारी, नरसिंहस्वामी सामान्यः न, प्रथमं तस्य दर्शनं करणीयम् एव। अहं भवते विरामं दास्यामि, श्वः एव प्रस्थानं करोतु इति उक्तवान्। अनन्तरदिने प्रातः एव उभौ अपि रामापुरं प्रति प्रस्थितवन्तौ। तत्र कमलाकरः पत्न्यै सुवर्णस्य कङ्गणद्वयं दत्त्वा उक्तवान्, एतत् उभयमपि मम अग्रजायाः। रामापुरे नवीनप्रकारकाणि कङ्गणानि लभ्यन्ते, अतः एतस्य परिवर्तनं कृत्वा अन्यत् आनयतु इति सा माम् उक्तवती आसीत्। अतः एतत् सुरक्षितं पेटिकायां स्थापयतु इति। रामपुरे प्राप्तिसमये मध्याह्नः जातः। तत्र काचित् धर्मशाला आसीत्। तत्र गत्वा कमलाकरः कामाक्षी च अधिकारिणं प्रकोष्ठं पृष्टवन्तौ। परन्तु अधिकारी प्रकोष्ठः रिक्तः नास्ति, सर्वे पूरिताः सन्ति इति उक्तवान्। अधिकारिणः वचनं श्रुत्वा कमलाकरेण किं करणीयम् इति न ज्ञातम्। तदा रामाशास्त्री यदा यदा अस्माकं गृहम् आगच्छति स्म तदा वदति स्म यत् भवन्तः रामापुरम् आगच्छन्ति चेत् मम धर्मशालायाम् एव वासं कुर्वन्तु इति कामाक्षी उक्तवती। रामाशास्त्रिणः नाम श्रुत्वा अधिकारी सम्भ्रान्तः सन्, एकः प्रकोष्ठः रिक्तः अस्ति, तत् मया विस्मृतम् आसीत् इति वदन् अनुक्षणम् एव ताभ्याम् एकं प्रकोष्ठं दत्तवान्। रामाशास्त्री नाम कः इति कामाक्षीं पृष्टवान् कमलाकरः। स्वस्य पितुः स्मरणार्थं रामाशास्त्री एव एतां धर्मशालां निर्मापितवान् इति कामाक्षी उक्तवती। एतं विचारं भवती कथं जानाति इति आश्चर्येण पृष्टवान् कमलाकरः। अन्तः आगमनसमये अहं भवनस्य पुरतः नामफलकं दृष्टवती इति वदन्ती कामाक्षी हसितवती। तस्याः समयस्फूर्तिं दृष्ट्वा कमलाकरः आश्चर्यचकितः। अनन्तरम् उभौ अपि स्नानादिकार्यं समाप्य मन्दिरं यावत् प्राप्तवन्तौ तावता मन्दिरस्य अर्चकः द्वारं पिधातुम् उद्युक्तः आसीत्। सः तौ उक्तवान्, इतः परं सायम् एव देवस्य दर्शनार्थम् अवकाशः इति। मया एकस्य एव दिनस्य विरामः प्राप्तः अस्ति, इदानीं किं करणीयम् इति कमलाकरः कामाक्षीं पृष्टवान्। तदा कामाक्षी यथा अर्चकः शृणुयात् तथा उक्तवती, अस्माकं देवदर्शनभाग्यं न स्यात्, भवतु नाम सर्वं भगवतः इच्छा। किम् अधिकचिन्तनेन मातामह्या यत् उपायनं दत्तं तत् बहिः विद्यमाने करण्डके स्थापयित्वा गच्छाम इति। बहिः समर्पणपात्रे स्थापितं धनं देवालयकार्यार्थम् उपयुक्तं भवति। नीराजनपात्रे यत् धनं स्थाप्यते तत् अर्चकः उपयोक्तुम् अर्हति इति जानाति कामाक्षी एवम् उक्तवती आसीत्। उपायनम् इति शब्दस्य श्रवणसमनन्तरम् एव पुनः अर्चकः द्वारम् उद्घाटयन्, आगच्छन्तु, बहु दूरात् आगताः स्युः भवन्तः, देवदर्शनं कृत्वा एव गच्छन्तु इति उक्तवान्। तृप्त्या देवदर्शनं कृत्वा समर्पणधनं नीराजनपात्रे स्थापयित्वा पत्या सह बहिः आगतवती कामाक्षी। भवत्याः कारणतः मातामह्याः इच्छा पूरिता। मातामह्या किं दत्तमासीत् इति पृष्टवान् कमलाकरः। तदा कामाक्षी हसन्ती उक्तवती, तत्र अन्यत् किमपि न आसीत्, केवलं वर्तिकाः आसन्। तासाम् उपयोगः तु सम्यक् एव कृतः।
इति। अपि वीथ्याम् आगच्छन्तौ आस्ताम्। तत्रैव मार्गपार्श्वे विद्यमानान् सुवर्णापनान् प्रदर्शयन् कमलाकरः कामाक्षीम् उक्तवान्, भवती धर्मशालां गत्वा सुवर्णकङ्कणद्वयम् अपि आनयतु। तावती काले अहं नूतनं कङ्कणं पश्यन् भवामि इति। कामाक्षी धर्मशालां गत्वा पेटिकातः कङ्कणं निष्कास्य यदा पश्यन्ती आसीत्, तदा कश्चित् युवकः तत्र आगतवान्। अहं सुवर्णापणे एव कार्यं करोमि। अचिरात् आपणः पिहितः भविष्यति। आपणस्य स्वामी शीघ्रं कङ्कणम् आनयतु इति मां प्रेषितवान् इति सः उक्तवान्। तस्य वचनं श्रुत्वा कामाक्ष्याः संशयः आगतः। सा तम् उक्तवती, कङ्कणैः सह चन्द्रहारम् अपि परिवर्त्य ददाति वा इति भवान् स्वामिनं पृष्ट्वा आगच्छतु इति। सः युवकः किञ्चित् कालानन्तरम् आगत्य स्वामी सूचितवान् यत् चन्द्रहारम् अपि आनयतु इति उक्तवान्। अनुक्षणं कामाक्षी, भोः वञ्चक, इदानीम् अहं रक्षकभटान् आह्वयामि इति उच्चस्वरेण उक्तवती। सः वञ्चकः तस्याः वचनं श्रुत्वा ततः धावितवान्। वीथ्यां पत्या उच्चैः उक्तम् आसीत् यत् धर्मशालां गत्वा कङ्कणम् आनयतु इति। तत् श्रुत्वा एव एषः वञ्चकः आगतवान् इति कामाक्षी ज्ञातवती। अनन्तरं कमलाकरः प्रवृत्तं सर्वं श्रुत्वा पत्न्याः चातुर्यं श्लाघितवान्। एवं सर्वाणि कार्याणि एकस्मिन् दिने एव समाप्य उभौ अपि यदा ग्रामं प्राप्तवन्तौ तदा अन्धकारः प्रसृतः आसीत्। तयोः गृहस्य द्वारस्य तालः न दृष्टः। अन्तः कोऽपि अस्ति इति ज्ञातवन्तौ। चोरः चोरः इति आक्रोशनं कर्तुं यावत् कमलाकरः उद्युक्तः, तावता कामाक्षी तूष्णीं तिष्ठतु इति पतिम् अभिनयेन सूचितवती। ततः सा द्वारं ताडयन्ती, स्वामिन्, वयं प्रयाणिकाः स्मः। इदानीम् अन्धकारः प्रसृतः अस्ति। अस्माकं समीपे आभरणानि सन्ति। अस्यां रात्रौ भवतः गृहे आश्रयं ददाति चेत् प्रातः वयम् इतः गच्छेम इति उक्तवती। अनुक्षणम् एव कश्चित् युवकः वातायनात् बहिः मुखं प्रसार्य एतौ परीक्षादृष्ट्या दृष्ट्वा आगत्य द्वारम् उद्घाटितवान्। कामाक्षी तस्मै स्वहस्ते स्थितां पेटिकां दत्त्वा, एतस्यां धनम् आभरणं च अस्ति। एतत् सुरक्षितं स्थापयतु। प्रातः एतत् नेष्यामि इति उक्तवती। सः युवकः अङ्गीकारपूर्वकं शिरः चालयन् पार्श्वस्थं प्रकोष्ठं गतवान्। अनुक्षणम् एव कामाक्षी प्रकोष्ठस्य द्वारं पिधाय कीलितवती। अनन्तरं सा कमलाकरम् उक्तवती, यदि पूर्वम् एव चोरः इति आक्रोशः कृतः स्यात्, तर्हि चोरः अन्यद्वारेण पलायितवान् स्यात्। इदानीं ग्रामप्रमुखम् आनयतु भवान् इति। पत्न्याः समयस्फूर्तिं दृष्ट्वा आश्चर्यचकितः कमलाकरः तस्याः हस्तद्वयम् अपि गृहीत्वा आनन्देन, भवती ग्राममुग्धा, बुद्धिहीना इति अहं भवतीम् उपहासितवान्, परन्तु भवती नगरमहिलायाः अपेक्षया अपि अधिकबुद्धिमती अस्ति। भवत्याः परिणयात् मम जीवनं सार्थकं जातम् इति वदन् ग्रामप्रमुखम् आनीतुं गतवान्। कथा समाप्ता।